कल्याणायुतपूर्णचन्द्रवदनां प्राणेश्वरानन्दिनीं पूर्णापूर्णतरां परेशमहिषीं पूर्णामृतास्वादिनीं सम्पूर्णां परमोत्तमाम् अमृतकलां विद्यावतीं भारतीं श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् एकारादिसमस्तवर्णविविधाकारैकचिद्रूपिणीं चैतन्यात्मकचक्रराजनिलयां चन्द्रान्तसञ्चारिणीं भावाभावविभाविनीं भवपरां तद्भक्तिचिन्तामणिम् श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् ईहाधिपरयोगिवृन्दविनुतां स्वानन्दभूतां पराम् पश्यन्तीं तनुमध्यमां विलसिनीं श्रीवैखरीरूपिणीम् आत्मानात्मविचारिणीं विवरगां विद्यां त्रिबीजात्मिकां श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् लक्ष्यालक्ष्यनिरीक्षणां निरुपमां रुद्राक्षमालाधरां त्रैक्षार्धाकृति दक्षवंशकलिकां दीर्घाक्षि दीर्घस्वरां भद्रां भद्रवरप्रदां भगवतीं भद्रेश्वरीं मुद्रिणीं श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् श्रीं बीजाङ्गतनादबिन्दुभरिताम् ओङ्कारनादात्मिकाम् ब्रह्मानन्दघनोदरीं गुणवतीं ज्ञानेश्वरीं ज्ञानदाम् इच्छाज्ञाकृतिनीं महीं गतवतीं गन्धर्वसंसेविताम् श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् हर्षोन्मत्तसुवर्णपात्रभरितां हीनोन्नताघूर्णिताम् ओङ्कारप्रियशब्दजालनिरतां सारस्वतोल्लासिनीं सारासारविचारचारुचतुरां वर्णाश्रमाकारिणीं श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम्
सर्वेशाङ्गविहारिणीं सकरुणां सन्नादिनीं नादिनीं संयोगप्रियरूपिणीं प्रियवतीं प्रीतां प्रतापोन्नताम् सर्वान्तर्गतिशालिनीं शिवतनू सन्दीपिनीं दीपिनीं श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् कर्मविवर्जितां कुलवतीं कर्मप्रदां कौलिनीं कारुण्याम्बुधि सर्वकामनिरतां सिन्धुप्रियोल्लासिनीं पञ्चब्रह्म सनातनातनगतां गेयां सुयोगान्विताम् श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् हस्युत्कुम्भनिभस्तनद्विदयतः हीनोन्नतादानताम् आराध्याभरणां सुरेन्द्रविनुतां शृङ्गारपीठालयां योन्याकारकयोनिमुद्रितकरां नित्यां नवार्णात्मिकाम् श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् लक्ष्मीलक्षणपूर्णभक्तवरदां लीलाविनोदस्थितां लाक्षारञ्जितपादपद्मयुगलां ब्रह्मेन्द्रसंसेवितां लोकालोकितलोककामजननीं लोकाश्रयाङ्कस्थिताम् श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् ह्रीङ्काराश्रितशङ्करप्रियतनुं श्रीयोगपीठेश्वरीं माङ्गल्यायुतपङ्कजाभनयनां माङ्गल्यसिद्धिप्रदां कारुण्येन विशेषिताङ्ग सुमहालावण्यसंशोभिताम् श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् सर्वज्ञानकलावतीं सकरुणां सर्वेश्वरीं सर्वगां सत्यां सर्वमयीं सहस्रदलजां सत्त्वार्णवोपस्थितां सङ्गासङ्गविवर्जितां सुखकरीं बालार्ककोटिप्रभाम् श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् सादिक्षान्तसुवर्णबिन्दुसुतनुं सर्वाङ्गसंशोभिताम् नानावर्णविचित्रचित्रचरिताम् चातुर्यचिन्तामणिं चित्रानन्दविधायिनीं सुचपलां कूटत्रयाधारिणीं श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् लक्ष्मीशानविधीन्द्रचन्द्रमकुटाद्यस्थाङ्गपीठाश्रिताम्
सूर्येन्द्वग्निमयैकपीठनिलयाम् त्रिस्थाम् त्रिकोणेश्वरीम् गोप्त्रीम् गर्वनिगर्विताम् गगनगाम् गङ्गाम् गणेशप्रियाम् श्रीचक्रप्रियबिन्दुतर्पणपराम् श्रीराजराजेश्वरीम् ह्रीं कूटत्रयरूपिणीं समयिनीं संसारिणीं हंसिनीं वामाचारपरायणीं सुकुलजां बीजावतीं मुद्रिणीं कामाक्षीं करुणार्द्रचित्तसहितां श्रीं श्रीत्रिमूर्त्यम्बिकाम् श्रीचक्रप्रियबिन्दुतर्पणपराम् श्रीराजराजेश्वरीम् या विद्या शिवकेशवादिजननी या वै जगन्मोहिनी या ब्रह्मादि पिपीलिकान्तजगदानन्दैकसन्दायिनी या पञ्चप्रणवद्विरेभनलिनी या चित्कलामालिनी तापायात् परदेवता भगवती श्रीराजराजेश्वरी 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 రాజరాజేశ్వరి స్తోత్రం విన్నారు.